हे गौरी शङ्करार्धाङ्गी यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणि कान्तकान्तां सुदुर्लभाम्। हे गौरी शङ्करार्धाङ्गी यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणि कान्तकान्तां सुदुर्लभाम्। हे गौरी शङ्करार्धाङ्गी यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणि कान्तकान्तां सुदुर्लभाम्। हे गौरी शङ्करार्धाङ्गी यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणि कान्तकान्तां सुदुर्लभाम्। हे गौरी शङ्करार्धाङ्गी यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणि कान्तकान्तां सुदुर्लभाम्। हे गौरी